नमो नमः। पत्राचारद्वारा संस्कृतशिक्षणयोजनायाम् इदमस्ति तृतीयं सोपानं। शिक्षानामके अस्मिन् तृतीये सोपाने भवतां सर्वेषां हार्दं स्वागतम्। प्रवेशः परिचयः इति सोपानद्वये वयं संस्कृतसम्बद्धान् कांश्चित् अंशान् ज्ञातवन्तः। अस्मिन् तृतीये सोपाने इतः अधिकान् अंशान् क्रमशः जानीमः। भवतां शिक्षा अध्ययनं यशस्वी भवतु, मङ्गलम् अस्तु। परिचयकक्षायां वयं विशेषणविशेष्यभावः, कर्तरिप्रयोगः, कर्मणिप्रयोगः, भावे प्रयोगः इत्येतान् अंशान् सम्यक् ज्ञातवन्तः स्मः एव। तथापि इदानीं तेषां त्रयाणाम् अंशानां पुनः स्मरणं कृत्वा ततः अग्रे गच्छामः। परिचयस्तरे वयं विशेषणविशेष्यभावः, कर्तरिप्रयोगः, कर्मणिप्रयोगः, भावे प्रयोगः इत्येतेषां विशेषम् अभ्यासं कृतवन्तः स्मः। तथापि इदानीम् आरम्भे एतेषाम् अंशानां पुनः स्मरणं कृत्वा ततः अग्रिमान् विषयान् जानीमः। तत्र आदौ वयं विशेषणविशेष्यभावं स्मरामः। कानिचित् वाक्यानि भवन्ति येषु विशेषतया शब्दद्वयं दृश्यते। यथा उत्तमः बालकः अस्ति, समीचीनः शिक्षकः अस्ति, उत्तमं फलम् अस्ति, उत्तमा गायिका अस्ति। एतादृशेषु वाक्येषु विशेषणविशेष्यभावः दृश्यते। सरलतया वक्तव्यं चेत् कस्मिंश्चित् वस्तुनि यः विशेषगुणः अस्ति तं गुणं यः शब्दः वदति तदेव विशेषणम्। यस्य विशेषगुणः उच्यते तदुच्यते विशेष्यम् इति। यथा उत्तमः बालकः इत्यस्मिन् वाक्ये बालके उत्तमत्वम् इति कश्चन विशेषगुणः अस्ति। तं विशेषगुणं यः शब्दः वदति तद् विशेषणम्। अतः उत्तमः इति विशेषणं। सः गुणः कस्मिन् अस्ति? बालके अस्ति। अतः बालकः इति तु विशेष्यम् अस्ति। एतं अंशं वयं ज्ञातवन्तः स्मः। विशेषणविशेष्यभावविषये विशेषतया एकं नियममपि वयं ज्ञातवन्तः स्मः। तत् किमित्युक्ते विशेष्यस्य यत् लिङ्गं, यद् वचनं, या विभक्तिः तत्सर्वमपि विशेषणमपि अनुसरति इति। अतः विशेष्यं पुल्लिङ्गम् अस्ति चेत् विशेषणमपि पुल्लिङ्गं भवति। विशेष्यं स्त्रीलिङ्गम् अस्ति चेत् विशेषणमपि स्त्रीलिङ्गं भवति। विशेष्यं नपुंसकलिङ्गम् अस्ति चेत् विशेषणमपि नपुंसकलिङ्गं भवति इति वयं ज्ञातवन्तः। एतानि वाक्यानि परिशीलयामः। यथा उत्तमः बालकः, उत्तमा बालिका, उत्तमं पुस्तकम्। त्रिषु अपि वाक्येषु उत्तम इत्येतदेव विशेषणं, किन्तु एकत्र उत्तमः इति पुल्लिङ्गे प्रयोगः, अन्यत्र उत्तमा इति स्त्रीलिङ्गे प्रयोगः, अन्यत्र उत्तमम् इति नपुंसकलिङ्गे प्रयोगः कृतः अस्ति। ततः अग्रे एतानि उदाहरणानि पठामः वयम्। उत्तमे बाले, उत्तमां बालाम्, उत्तमस्य पुस्तकस्य। उत्तमे बाले, अत्र तु बाले इति सप्तमीविभक्तेः प्रयोगः कृतः अस्ति। अतः उत्तमा इति विशेषणमस्ति, तदपि उत्तमे इति सप्तमीविभक्तौ प्रयुक्तमस्ति। एवमेव उत्तमां मालाम्, अत्र मालाम् इति विशेष्यस्य द्वितीया विभक्तिः अस्ति, अतः विशेषणस्यापि उत्तमाम्
इति द्वितीयविभक्तौ प्रयोगः कृतः अस्ति। अग्रिमे वाक्ये उत्तमस्य पुस्तकस्य, पुस्तकस्य इति विशेष्यस्य षष्ठीविभक्तिप्रयोगः कृतः अस्ति। अतः विशेषणस्यापि उत्तमस्य इति षष्ठीविभक्तिप्रयोगः कृतः अस्ति। अग्रिमेषु त्रिषु वाक्येषु वचनस्य विषये अवधानं दद्मः। उत्तमेन बालकेन, उत्तमाभ्यां बालकाभ्याम्, उत्तमैः बालकैः। प्रथमवाक्ये विशेष्यस्य एकं वचनमस्ति, उत्तमेन बालकेन। बालकेन इत्यस्ति, अतः अत्रापि उत्तमेन इति एकवचनमेव। द्वितीयवाक्ये उत्तमाभ्यां बालकाभ्यां, बालकाभ्याम् इति विशेष्यस्य द्विवचनमस्ति, अतः विशेषणस्यापि द्विवचनं प्रयुक्तमस्ति, उत्तमाभ्याम् इति। तृतीयवाक्ये उत्तमैः बालकैः, बालकैः इति विशेष्यं, तत्र तृतीयाविभक्तौ बहुवचनमस्ति, अतः उत्तमशब्दस्यापि बहुवचनस्य प्रयोगः क्रियते, उत्तमैः बालकैः इति वाक्यम्। एवं विशेषणविशेष्यभावे सर्वेषु प्रसंगेषु विशेषणं विशेष्यस्य लिंगं वचनं विभक्तिं च अनुसरति। विशेषणविशेष्यभावे अग्रिमः अंशः अस्ति संख्यानां विषये। संस्कृते संख्याः अपि विशेषणानि भवन्ति। यदि विशेषणानि भवन्ति तर्हि तत्रापि विशेषणविशेष्यभावस्य अयमेव नियमः अनुवर्तते। अतः एतानि उदाहरणानि परिशीलयन्तु। एकः पुरुषः, एका महिला, एकं पुस्तकं। पुरुषः इति पुल्लिङ्गशब्दः विशेष्यम् अस्ति, अतः एकशब्दः यत् विशेषणमस्ति तदपि तस्मिन् वाक्ये पुल्लिङ्गे प्रयुक्तमस्ति, एकः पुरुषः। एवमेव एका महिला, महिला इति शब्दः स्त्रीलिङ्गशब्दः अस्ति, अतः तस्मिन् वाक्ये विशेषणत्वेन एकशब्दः प्रयुक्तः अस्ति, अतः एका महिला। एवमेव एकं पुस्तकम् इति नपुंसकलिङ्गे प्रयोगः कृतः अस्ति। अग्रे एकस्मै पुरुषाय, एकां महिलाम्, एकस्मिन् पुस्तके, एतेषु वाक्येषु विशेषणं विशेष्यस्य विभक्तिम् अनुसरति इत्येतत् द्रष्टुं शक्नुमः। एवमेव एकेन पुरुषेण, द्वाभ्यां पुरुषाभ्यां, त्रिभिः पुरुषैः, एतेषु वाक्येषु विशेषणस्य विशेष्यस्य वचनस्य अनुसरणं द्रष्टुं शक्यम्। ततः अग्रे संस्कृतभाषायां प्रथमः, द्वितीयः, तृतीयः, पञ्चमः, दशमः, विंशतितमः इत्यादि रूपाणि प्रयुज्यन्ते। एतानि रूपाणि वस्तुतः पूरणप्रत्ययान्तरूपाणि इति कथ्यन्ते। पूरणप्रत्ययान्तरूपाणि अपि विशेषणानि भवन्ति। पुनः एतानि अपि विशेषणानि विशेष्यस्य लिङ्गं वचनं विभक्तिं च अनुसरन्ति। यथा प्रथमः पुत्रः, द्वितीया कन्यका, चतुर्थः पाठः, एतेन क्रमेण एतेषां प्रयोगः भवति। ततः अग्रे कश्चित् बालकः, काचित् बालिका, किञ्चित् पुस्तकं, कश्चन बालकः, काचन बालिका, किञ्चन पुस्तकम्। एतेषु वाक्येषु चित् चन इति अव्ययद्वयं किं शब्देन सह प्रयुक्तमस्ति। तदा यानि सिद्ध्यन्ति कश्चित्, किञ्चित्, काचित्
इत्यादीनि रूपाणि सन्ति, तानि अपि विशेषणानि भवन्ति। पुनः एतानि अपि विशेषणानि विशेष्यस्य लिङ्गं, वचनं, विभक्तिं च अनुसरन्ति। अतः एव कश्चन बालकः क्रीडति, केनचित् बालकेन एषा वार्ता श्राविता इत्यादीनि वाक्यानि सिद्धानि भवन्ति। अतः एव कश्चन बालकः क्रीडति, केनचित् एषा वार्ता श्राविता इत्यादीनि वाक्यानि सिद्धानि भवन्ति। परिचयपाठे वयं विधिलिङ्ग्लकारस्य प्रयोगमपि ज्ञातवन्तः। विधिलिङ्ग्लकारः संभावना इत्यर्थेपि क्रियते, विधिः इत्यर्थेपि क्रियते। प्रथमं संभावनार्थे कथं प्रयोगः भवति इति वयं स्मरामः। यथा अद्य सायं महती वृष्टिः भवेत्, नाम वृष्टिः भवेत्, कदाचित् न भवेत् अपि, एषः संभावनां करोति। अतः वदन्नस्ति अद्य सायं महती वृष्टिः भवेत् इति। एवमेव विधिः नाम आज्ञा इत्यर्थेपि अस्य लकारस्य प्रयोगः क्रियते। यथा भवान् धर्मं पालयेत्। एवं विधिलिङ्ग्लकारस्य प्रयोगमपि वयं परिचयस्तरे एव ज्ञातवन्तः स्मः। इदानीं केवलं पुनस्मारणं कृतमस्ति। परिचयपाठे कर्तरिप्रयोगः, कर्मणि प्रयोगः, भावे प्रयोगः इति त्रीन् प्रयोगान् वयं ज्ञातवन्तः स्मः। यथा रामः पाठं पठति इति कर्तरिप्रयोगः वर्तमानकाले, रामेण पाठः पठ्यते इति कर्मणि प्रयोगः वर्तमानकाले, रामः पाठम् अपठत् इति कर्तरिप्रयोगः भूतकाले, रामेण पाठः अपठ्यत इति कर्मणि प्रयोगः भूतकाले, रामेण पाठः अपठ्यत इत्यत्र रामेण पाठः पठितः इत्यपि प्रयोक्तुं शक्यते। किन्तु पठितः इति तु क्त प्रत्ययान्तं रूपम् इति स्मर्तव्यम् अस्माभिः। रामः पाठं पठतु एषः कर्तरिप्रयोगः, क्रियापदस्य लोट्लकाररूपस्य प्रयोगः कृतः अस्ति। एतस्य प्रयोगपरिवर्तनं यदा कुर्मः, रामेण पाठः पठ्यताम्, एषः कर्मणि प्रयोगः, लोट्लकारः, किन्तु कर्मणि लोट्लकारः अत्र प्रयुक्तः अस्ति। रामः पाठं पठेत्, एतत् विध्यर्थकं वाक्यमस्ति कर्तरिप्रयोगे। अस्य कर्मणि प्रयोगे यदा परिवर्तनं कुर्मः वयं, तदा रामेण पाठः पठनीयः अथवा रामेण पाठः पठितव्यः इति वदामः। अत्र पठनीयः इति अनियर् प्रत्ययान्तं रूपमस्ति, पठितव्यः इति तु तव्यत् प्रत्ययान्तं रूपम् इति स्मर्तव्यम् अस्माभिः। सकर्मकधातूनां प्रयोगः द्विविधः भवति, कर्तरिप्रयोगः, कर्मणि प्रयोगः इति। अकर्मकधातूनां प्रयोगः अपि द्विविधः भवति, कर्तरिप्रयोगः, भावे प्रयोगः इति। भावे प्रयोगमपि वयं ज्ञातवन्तः, स्मरामः। यथा वृक्षः कम्पते, एषः सकर्मकः प्रयोगः, वृक्षेण कम्प्यते, एषः भावे प्रयोगः। वृक्षः कम्पते, वृक्षेण कम्प्यते, एतस्मिन् वाक्यद्वयेपि यस्य धातोः प्रयोगः कृतः अस्ति सः धातुः अकर्मकः अस्ति। अतः वृक्षः कम्पते इति कर्तरिप्रयोगः, वृक्षेण कम्प्यते इति भावे प्रयोगः। सः प्रयोगः वर्तमानकालिकः आसीत्। इदानीं भूतकाले कथं प्रयोगः भवति इति पश्यामः। पर्णानि अपतन् इति कर्तरिप्रयोगः, पर्णैः अपत्यत इति भावे प्रयोगः। एतमेव अभिप्रायम् अन्येन प्रकारेणापि वक्तुं शक्नुमः।
पर्णैः पतितम् इति। किन्तु पतितम् इति तु क्तप्रत्ययान्तं रूपमस्ति। एवमेव त्वं यतस्व इति कर्तरिप्रयोगः। अस्य भावे प्रयोगः भवति त्वया यत्यताम् इति। सः प्रयोगः आज्ञार्थकः आसीत्। विध्यर्थे प्रयोगः एवं भवति भवान् उपविशेत् इति कर्तरिप्रयोगः। भवता उपवेष्टव्यम् इति भावे प्रयोगः। एवं कर्तरिप्रयोगः, कर्मणि प्रयोगः, भावे प्रयोगः इति त्रीनपि प्रयोगान् वयं परिचयपाठे ज्ञातवन्तः स्मः। परिचयपाठेषु वयं क्रियापदानां विषये सम्यक् ज्ञानं प्राप्तवन्तः स्मः। यथा पठति, पठतः, पठन्ति। एवमेव वदति, वदतः, वदन्ति, क्रीडति, क्रीडतः, क्रीडन्ति इत्यादीनि रूपाणि भवन्ति। अत्र पश्यन्तु, पठ इति धातुः अस्ति, ति, तः, न्ति इति धातुना सह येषां योजनं कृतमस्ति ते आख्यातप्रत्ययाः इति कथ्यन्ते। तेषामेव तिङ् प्रत्ययाः इति अन्यत् नाम। यथा धातुना सह तिङ् प्रत्ययानां योजनं क्रियते तथैव कृत् प्रत्ययानामपि योजनं क्रियते। तदा यानि रूपाणि सिद्धानि भवन्ति तानि कृदन्तरूपाणि इति कथ्यन्ते। किन्तु एतानि कृदन्तरूपाणि वस्तुतः क्रियापदानि नैव, एतानि नामपदानि एव। विशेषणत्वेन एतेषां प्रयोगः क्रियते, क्रियापदस्य कार्यमपि एतानि कुर्वन्ति एव। एवं चेदपि सर्वाणि अपि कृदन्तानि विशेषणानि एव भवन्ति इत्यपि न। यथा क्त्वा, तुमुन् इत्यादि प्रत्ययान्तानि रूपाणि तु अव्ययानि भवन्ति। येषाम् अन्ते कृत् प्रत्ययाः सन्ति ते कृदन्ताः। किन्तु कृत् प्रत्ययाः नाम के इति प्रश्नं पृच्छन्ति चेत् कृत्प्रत्ययाः बहवः सन्ति। परिचयपाठे पदसङ्ग्रह इत्यत्र केषाञ्चित् रूपाणां परिचयं वयं प्राप्तवन्तः स्मः। विशिष्य अस्मिन् पाठे वयं शतृ इत्येतस्य कृत् प्रत्ययान्तरूपस्य ज्ञानं सम्यक् जानीमः। अस्मिन् पाठे वयं विशेषतया शत्रुप्रत्ययान्तरूपाणाम् अभ्यासं कुर्मः। शत्रुप्रत्ययान्तानि रूपाणि कथं भवन्ति इति वयमिदानीं पश्यामः। एतानि वाक्यानि परिशीलयामः। छात्रः पठन् निद्रां कृतवान्। बालः क्रीडन् मुदितवान्। सः नमन् प्रार्थयति। अशोकः गच्छन् धेनुं दृष्टवान्। भक्तः देवं पश्यन् प्रदक्षिणं कृतवान्। एषः सुरां पिबन् लोकमेव विस्मृतवान्। यः धावन् आगतवान् सः गोपालः। वटुः श्लोकं स्मरन् उच्चारितवान्। रजकः वस्त्रं क्षालयन् तिष्ठति। लेखकः लिखन् एव गानं शृणोति। शिशुः स्खलन् पतितवान्। गायकौ गायन्तौ नेत्रे
निमीलितवन्तौ यात्रिकौ मार्गं पृच्छन्तौ तीर्थयात्रां कृतवन्तौ कपयः खादन्तः एव उत्पतितवन्तः दुर्जनाः निन्दन्तः एव तृप्तवन्तः सर्वे मिलन्तः सम्भाषणम् आरब्धवन्तः नृपाः न्यायम् अनुसरन्तः प्रजाः रक्षितवन्तः भारवाहाः पेटिकां वहन्तः एव पानीयं पीतवन्तः आरक्षकाः सर्वान् परिशीलयन्तः अग्रे गतवन्तः मार्गदर्शकाः इतिहासं वर्णयन्तः देवालयं दर्शयन्ति। एतेषु वाक्येषु वर्णमयैः अक्षरैः यानि मुद्रितानि सन्ति तानि सर्वाणि शत्रन्तानि रूपाणि सन्ति। इदानीं वयं शत्रुप्रत्ययान्तस्य प्रयोगविषये कांश्चित् अंशान् जानीमः। सामान्यतः तात्कालिकक्रिया इत्यर्थं बोधयितुं शत्रुप्रत्ययस्य प्रयोगः क्रियते। शत्रु इत्येषः प्रत्ययः। अत्र वस्तुतः षकारः अस्ति, पुनः अकारः अस्ति, तकारः अस्ति, अनन्तरं ऋकारः अस्ति। किन्तु यदा धातुना सह अस्य योजनं भवति तत्र षकारः गच्छति, ऋकारः गच्छति, अत् इति भागः शिष्यते। यथा पठामः, पठ धातुः शत्रुप्रत्ययस्य योगः भवति, अत् इत्येतावानेव भागः शिष्यते, मिलित्वा पठत् इति रूपं भवति। लिख धातुः शत्रुप्रत्ययः, अत् इति भागः शिष्यते, मिलित्वा लिखत् इति रूपम्। क्रीड धातुः शत्रुप्रत्ययः, क्रीडत् इति रूपकम्। क्रीड धातुः शत्रुप्रत्ययः, क्रीडत् इति रूपम्। उपविश, उप इति उपसर्गः, उपविश तेन सह शत्रुप्रत्ययस्य योगे जाते सति उपविशत् इति रूपं सिद्धं भवति। पठत्, लिखत्, क्रीडत्, उपविशत् इत्यादि शत्रन्तानि यानि रूपाणि वयमिदानीं दृष्टवन्तः तानि सर्वाणि प्रातिपदिकानि सन्ति। तानि त्रिषु अपि लिङ्गेषु रूपाणि प्राप्नुवन्ति। यथा पठन् इति पुल्लिङ्गे रूपं, पठन्ती इति स्त्रीलिङ्गे रूपं, पठत् इति नपुंसकलिङ्गे रूपम्। एवमेव क्रीडन्, क्रीडन्ती, क्रीडत् इति त्रिषु लिङ्गेषु प्रयोगः भवति। एवमेव लिखन्, लिखन्ती, लिखत्, क्रीडन्, क्रीडन्ती, क्रीडत्, उपविशन्, उपविशन्ती, उपविशत् इत्येवं त्रिषु अपि लिङ्गेषु एतेषां प्रयोगः भवति। शत्रुप्रत्ययान्तरूपाणि नामपदानि विशेषणानि भवन्ति इति पूर्वमुक्तमस्ति। शत्रन्तरूपाणि नामपदानि विशेषणानि च भवन्ति। अतः एव तेषां त्रिषु अपि लिङ्गेषु, त्रिषु अपि वचनेषु, सप्तसु अपि विभक्तिषु प्रयोगः भवति। शत्रुप्रत्ययान्तानि रूपाणि कीदृशानि भवन्ति इति ज्ञातुं वयमिदानीं प्रयत्नं कुर्मः। यस्य कस्यचिदपि धातोः पुल्लिङ्गे प्रथमाविभक्तौ एकवचने शत्रन्तं रूपं किं भवति इति ज्ञातुं कश्चन सरलः मार्गः अस्ति। तस्य धातोः लट्लकारस्य प्रथमपुरुषबहुवचनरूपम् अस्माभिः स्मर्तव्यं। यथा पठति, पठधातुः अस्ति, तस्य धातोः प्रथमपुरुषे
बहुवचनरूपं भवति पठन्ति इति रूपं भवति। एवमेव लिखधातोः लट्लकारे प्रथमपुरुषबहुवचनरूपं भवति लिखन्ति इति भवति। अत्र पठन्ति इत्यत्र ति इति भागं त्यजामः चेत् पठन् इति यः भागः तिष्ठति तदेव शत्रन्तं रूपम्। लिखन्ति इत्यत्र ति इति अंशं त्यजामः चेत् लिखन् इति रूपं तिष्ठति तदेव शत्रन्तं रूपं। तन्नाम लट्लकारस्य प्रथमपुरुष बहुवचनरूपं यदस्ति तत्र ति इति अंशं त्यजामः चेत् यः भागः शिष्यते तदेव शत्रन्तं रूपं पुल्लिङ्गे। यथा क्रीडन्ति मध्ये क्रीडन् इति, तिष्ठन्ति इत्यत्र तिष्ठन्, पिबन्ति इत्यत्र पिबन्, पश्यन्ति इत्यत्र पश्यन् इति रूपाणि भवन्ति। कानिचित् रूपाणि वयं पश्यामः। एवम् एकवचनरूपं ज्ञातं चेत् ततः द्विवचनरूपं कथं, बहुवचनरूपं कथम् इति प्रश्नः भवितुम् अर्हति। तानि रूपाणि एवं भवन्ति। पठन्निति एकवचनं, पठन्तौ इति द्विवचनं, पठन्तः इति बहुवचनं। एवमेव लिखन्निति एकवचनं, लिखन्तौ इति द्विवचनं, लिखन्तः इति बहुवचनं। तथा अन्यानि रूपाणि अपि वयम् ऊहितुं शक्नुमः। यथा पश्यन्, पश्यन्तौ, पश्यन्तः, तिष्ठन्, तिष्ठन्तौ, तिष्ठन्तः इत्येवं क्रमेण अन्यानि रूपाणि वयं जानीमः। अधुना अनेन क्रमेण एव वयम् अभ्यासं कुर्मः। तत्र कस्यचिदपि धातोः शत्रुप्रत्ययान्तरूपं प्रथमाविभक्तौ एकवचने किं रूपं भवति इति ज्ञातुमेव प्रथमः अभ्यासः अस्ति। यथा क्रीडति इति लट्लकाररूपं दत्तमस्ति, तस्य बहुवचनरूपं वक्तव्यं क्रीडन्ति। ति इति भागः परित्यक्तव्यः। यः भागः शिष्यते क्रीडन् इति पुल्लिङ्गे प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति। तेनैव प्रकारेण अस्माभिः लट्लकारस्य बहुवचनरूपं वक्तव्यम्। अनन्तरं ति इति भागः त्यक्तव्यः। शिष्टः भागः यः अस्ति तदेव शत्रन्तं रूपं भवति पुल्लिङ्गे। यथा नमति, नमन्ति, नमन् इति शत्रन्तं रूपं पुल्लिङ्गे। ततः अग्रे गच्छति, गच्छन्ति, गच्छन्, पश्यति, पश्यन्ति, पश्यन्, धावति, धावन्ति, धावन्, मिलति, मिलन्ति, मिलन्, यच्छति, यच्छन्ति, यच्छन्, स्मरति, स्मरन्ति, स्मरन्, वहति, वहन्ति, वहन्, ताडयति, ताडयन्ति, ताडयन्, नृत्यति, नृत्यन्ति, नृत्यन्, भजति, भजन्ति, भजन्, दण्डयति, दण्डयन्ति, दण्डयन्, कुप्यति, कुप्यन्ति, कुप्यन्, प्रविशति, प्रविशन्ति, प्रविशन्। एतावता वयं शत्रुप्रत्ययान्तस्य पुल्लिङ्ग एकवचनरूपं कीदृशं भवति इति ज्ञातुं शक्तवन्तः। पुल्लिङ्गे एकवचनरूपाणाम् अभ्यासः अस्माभिः कृतः। इतः परं बहुवचनरूपाणि कीदृशानि भवन्ति इति अग्रिमम् अभ्यासं कुर्मः। अस्मिन् अभ्यासे केषाञ्चित् धातूनां लट्लकाररूपाणि दर्शितानि सन्ति। तेषां शत्रुप्रत्ययान्तरूपम् एकवचनं बहुवचनं च अस्माभिः वक्तव्यम्।
यथा उदाहरणे दर्शितमस्ति तथा अस्माभिः तानि रूपाणि लेखनीयानि। यथा पाठयति इति लट्लकाररूपम् अस्ति, पाठयन्निति एकवचनं, पाठयन्तः इति बहुवचनं। एवमेव अनुसरति, अनुसरन्, अनुसरन्तः। आलपति, आलपन्, आलपन्तः। स्खलति, स्खलन्, स्खलन्तः। गायति, गायन्, गायन्तः। पृच्छति, पृच्छन्, पृच्छन्तः। वर्णयति, वर्णयन्, वर्णयन्तः। परिशीलयति, परिशीलयन्, परिशीलयन्तः। कीलयति, कीलयन्, कीलयन्तः। भाययति, भाययन्, भाययन्तः। प्रविशति, प्रविशन्, प्रविशन्तः। अग्रिमः अभ्यासः अस्ति उदाहरणानुगुणं वाक्यानि परिवर्तयत इति। उदाहरणवाक्ये क्रियापदद्वयं भवति। यत्र परिवर्तनम् अस्माभिः करणीयमस्ति तत्र प्रथमस्य क्रियापदस्य स्थाने शत्रन्तं रूपं प्रयोक्तव्यं। यथा शिशुः धावति, पतति। शिशुः धावन् पतितः। अनुजः आगच्छति, वदति। अनुजः आगच्छन् वदति। पिता पश्यति, पृच्छति। पिता पश्यन् पृच्छति। राघवः जिघ्रति, तुष्यति। राघवः जिघ्रन् तुष्यति। श्रीनिवासः वादयति, नृत्यति। श्रीनिवासः वादयन् नृत्यति। रजकः क्षालयति, पश्यति। रजकः क्षालयन् पश्यति। बालकः इच्छति, स्पृशति। बालकः इच्छन् स्पृशति। शिक्षकः पाठयति, लिखति। शिक्षकः पाठयन् लिखति। कृष्णः चोरयति, चिन्तयति। कृष्णः चोरयन् चिन्तयति। अग्रिमः अभ्यासः अस्ति शत्रन्तं पदं प्रयुज्य एकं वाक्यं कुरुत इति। नाम अधः वाक्यद्वयं प्रदत्तमस्ति। भवद्भिः द्वयोः वाक्ययोः योजनं करणीयं। तदा शत्रन्तस्य प्रयोगः करणीयः। कथमिति चेत् युवकाः यानं चालयन्ति, सम्भाषणं कुर्वन्ति। युवकाः यानं चालयन्तः सम्भाषणं कुर्वन्ति। परन्तु स्मरणीयं पूर्वतने अभ्यासे शत्रन्तस्य एकवचनरूपस्य प्रयोगः आसीत्। एतेषु सर्वेषु वाक्येषु शत्रन्तस्य बहुवचनरूपाणां प्रयोगः अस्ति। यथा युवकाः यानं चालयन्ति, सम्भाषणं कुर्वन्ति। युवकाः यानं चालयन्तः सम्भाषणं कुर्वन्ति। चालयन्तः इति तु बहुवचनरूपम् अस्ति। अग्रिमेषु अभ्यासेषु अपि तथैव। व्याघ्राः हरिणं पश्यन्ति, शीघ्रं धावन्ति। व्याघ्राः हरिणं पश्यन्तः शीघ्रं धावन्ति। अर्चकाः मन्त्रं वदन्ति, अर्चनां कुर्वन्ति। अर्चकाः मन्त्रं वदन्तः अर्चनां कुर्वन्ति। धीवराः जालं प्रसारयन्ति, गीतं गायन्ति। धीवराः जालं प्रसारयन्तः गीतं गायन्ति।
बालकाः आसन्दे उपविशन्ति पुस्तकं स्वीकुर्वन्ति। बालकाः आसन्दे उपविशन्तः पुस्तकं स्वीकुर्वन्ति। तरुणाः धनं सम्पादयन्ति आनन्दम् अनुभवन्ति। तरुणाः धनं सम्पादयन्तः आनन्दम् अनुभवन्ति। अध्यापकाः पाठं बोधयन्ति प्रश्नान् पृच्छन्ति। अध्यापकाः पाठं बोधयन्तः प्रश्नान् पृच्छन्ति। एतेषां सर्वेषां प्रश्नानामपि उत्तरं भवतां पाठस्य अन्ते दत्तं भवति। भवन्तः तेन सह तुलनां कृत्वा स्वकीयम् उत्तरं सम्यगस्ति वा नास्ति वा इत्यपि जानन्तु।